హనుమత్తైరోనాశమష్టాగమానందృతపదే జే ప్రత్యంతశ్యంజాయాశీయంతే తన్మేషమేషకపాలం ఇయమ్ వానుమగే ఇయమ్ నిరవదే హైరేణ పూర్వేణ ప్రచరదే ఆత్మానమేవ నిర్వదగతే శేషకపాలో భవతి శేషభైవ నిర్వదగతే చతుస్వాగాధిపత్యేషు సర్గోభూత్వాజ్ఞోత్య అధ్వర్యమానం గ్రహణ్యాహుత్యైవమయతి నాధ్వర్యమ్మయమాన చేయంతి సభ్యనిర్యత్యేభాగేయమ్ సిమాన్ విజయంతి నిర్వదయ్యాహిత్యాహిత్యాహోదే అంగుష్టాభ్యాం జుహోతి అంధర ఏవ నిర్వదయతే పృష్టం వాస పృష్టదోషం దక్షిణ ఏతద్వే నిర్వృత్తే రూపం రూపేణైవ నిర్వృతిం నిరవదయతే అప్రదేక్షమాయంతే నిర్వృత్యా అంతరిహిత్యే స్వాహానమోదైకం చకారే త్రిగాధిపత్యే జుహోతి ఆహుత్యేవ నపత్యం తోగాధిపత్యముపావర్తంతే ఆనుభవేన ప్రజలతి ఇయమ్ వా అనుమతి ఇయమేవాస్మే రాజ్యమనుమన్యతే హేమం దక్షిణ ఇమామే హేమం కృతే ఆదిత్యం శరణ్యం కృతి ఉభయే ప్రేమ ప్రజా సుభిషిచ్యతే శరీరేషు చ మానసేషు చ పరో దక్షిణ పరోరి రాజ్యం సమర్థే ఆజ్ఞామే సమమేకాదశిరవాన్యం కృతి ఖడ్గస్తర్వా దేవతా క్రిస్తల్యజ్ఞ హేమయజ్ఞావరుంధే కామనోభీరక్షిణ హద్వీ హేనా హద్వామన హేణవే కవస్తమధ్యే అగ్నే సోమేకాదశకపాలే అగ్నే సోమాభ్యాం వా ఇంద్ర వృత్రమహన్యే హేగ్నే సోమేకాదశకపాలే ఆత్రఘ్నమే విజిత్తే హిరణ్యం దక్షిణ అసమర్థ్యే ఇంద్రవృత్రకం హత్వా దేవతాభిచ్చేంద్రియేణ్రాజ్యమేకాదశకపాలమపశ్యేంద్రాజ్యమేకాదశకపాలందంతమేంద్రాజ్యమేకాదశకపాలందంతమేవదాక్షిణ ఇంద్రస్తమధ్యే ఆగ్నేయమస్తాగమానం నిల్పవతి హైందర్నభే శిరాగ్నేయో భవతి అగ్నిర్వేయజ్ఞముఖం యజ్ఞముఖమేవ్యం పురస్కారైంద్రన్నభే ఇంద్రియమేవారంధే గర్భోభీదక్షిణ యద్వై హేనాగ్నేయ యదృషభైంద్రస్తమధ్యే రామభిర్వే ప్రజాబోషభే రామభూతా నామాశ్చన్ ఆపరాభరన్ ఆగ్రేణం భవతి హుతాజ్యాయ యజమానశ్చామరాభావాయ హేరామోషభే స్వాజిమయో ఆయుంద్రాగ్నేయతయనా సాగేతమేంద్రాగ్నం ద్వాదశకపాలం జగప్రమాతాం యమేంద్రాగ్నం భవత్యజ్జిత్యే ద్వాదశకపాలా భవతి ద్వాదశమాసా సంవత్సరః సంవత్సరే నైవాత్మాన్నమవరుంధె ఐశ్వరేవస్వద్భవతి ఐశ్వరేవం వా అన్నం అన్నమేవాత్మైశ్వరయతి ప్రథమగోత్సవ దక్షిణ అసమర్థ్యై సౌమ్యగ్యశ్చామాగం సమంజల్గవతి సోమవాహరిక్షపక్షస్య రాజా హరిక్షపక్షమేవాత్మైశ్వరయతి పాదో దక్షిణ సౌమ్యగోహిదేవతమర్థ్యై హరస్పత్తి చరంజర్వతి హరస్పతం విశ్వమేవాబంధే విశ్వలోకా దక్షిణాభివృద్ధ్యై హే దివాగేషముఖాభివృద్ధ్యాగే దేవతాయాగేది హస్తావేదాని హరేకు
विभवन्ति अष्टाक्षरागायत्री गायत्रोर्जिः ैश्वरे प्रजापदे प्रजा अदृजता सा कृष्टान प्राजायन्ता सोऽरकामयता आम्याः प्रजनयेयमिति सप्रजापदये सुषमदधात् सोऽसोऽच प्रजानिच्छमानः सर्पाद्यम् च प्रजाभुनक्तिरम् जना सार्वभौतोजल प्रजामिच्छमानौ सात्वज्ञमप्यदशते आज्ञरध्यैत् स्वभावनेतोदधात् हरिताप्यायत् सर्वसरीवाचमदधात् पूषाकोचयते एवा एतेऽर्थम् ब्रह्मपरस्य प्रयुज्यन्ते एतेवा पुष्टिपदयः संवर्तरे प्रजापते संवर्तरेण इवात्मये प्रजा प्राजनयत् हा प्रजा जाता मरुतोऽभिनन् अस्मानभिलप्तायुक्षते अपि हरेकम् प्रजापतन्मातरकम् सप्तकपालमपश्यते हन्यरवदे तदो वे प्रजाभ्यो कल्पदा हन्मारुतो निर्गत्यैः प्रजानामघाताय सप्तकपाल भवति सप्तगणादैमरुतः कनसेवात्मैलिशम् कल्पयते स प्रजापतिरसोचते गात्मौर्वाः प्रजावृक्षे मरुतस्ता अवधितुः कथमपरास्तुचयति सस्य सुष्माङ्गम् भोधम् निरवर्तत सद्भिरहरते फलपोषयते तत्रायायत आङ्गस्य वा एतद्रूपम् यदा मिक्षाः यद्यद्धरति प्रजायेव तद्यजमानः पोषयति ऐश्वर्यद्यामिक्षा भवति ऐश्वर्यद्या वे प्रजाः प्रजा एवात्मै प्रजनयति काचिनमानयति प्रजास्त्रैव प्रजाता प्रजयतो दधाति व्यापारविषये भवति प्रजा एव प्रजाताज्ञापापृथिवेभ्यामभयपरिगृह्णाति हेमार्थासंयत्तावन् निरभ्रवीर मामघ्रे यथा मयाङ्गेनापुराञ्जलेभ्यति माम् विलीनमिति सोमो ब्रवीर मयाज्ञाजलेभ्यति माम् विलीनमिति सविता मया पुरूराजलेभ्यति माम् च पृच्छेमिति सरस्वते इन्द्रियम् बोहन्धास्यामेति माम् पञ्चममिति पूषा हयाप्रतिष्ठयाजयश्रेनापुराणजयन् सोमेन राज्ञाः सवित्रासूताः सरस्वतीन्द्रियमधारे ऊषा प्रतिष्ठाभीत् ततो वेदेवाध्येयन्तान् यदेतानि विजित्यै मोत्तरवेदिमुपवते कशवो वा उत्तरवेदिः हरदायि भक्ष्येतरिः पशवः तदुद्धरिषद्भवति माता पिता पुत्रः सदेव तन्मिथुनम् उद्भन्धर्भोजरायो सदेव तन्मिथुनम् हेधा परिषत्सन्नब्धम् भवति हे इमे लोकाः एष्णेव लोकेरसुप्रतिष्ठते एकथा पुनः सन्नब्धम् भवति एकैवक्ष्ययम् लोकः हस्तिन्नेव तेन लोकेण प्रतिष्ठते ऋतुवो भवन्ति रथमजामेव पश्चिमवरुन्धे रथमजावत्सो दक्षिणासमृद्ध्यै पशदाज्यम् गृह्णाति पशुपाले पशदाज्यम् पशुमेवावरुन्धे पञ्चगृहीतम् भवति त्वाम् चापि पशवः बहुरूपम् भवति बहुरूपाहि पशवः समृद्ध्यै हर्ज्यम् वन्धन्ते हर्ज्यमुपाहे प्रजापरि प्रजा अनृजता हरण्यम् वन्धन्ते हर्यमुखा एव प्रजायजमानसृजते हवप्रजायुज्यन्ते हवानौ राजाः हस्तौ हरे पुंसे त्वालाधारौ त्वालाज्यभागौ त्रिपुंसत्सम्पद्यन्ते त्रिपुंसदक्षरा विराज अन्नम् विराज विराजयिवान्नाद्यमवरुन्धे यजमानो वा एकपालः हे राज्यम् यदेककपाल आज
यजमानयति यजमानयजपासमर्जयति यजमानो वाजपालः पशुपराज्यम् यदेकपालाज्यमानयति यजमानयेन पशुभिस्समर्जयति यदल्पमानयेत् अल्पायनम् पशवभुञ्जन्तमुपदृष्टेण यद्भक्त्वानयेत् भगवयेणम् पशवभुञ्जन्तमुपतिष्ठेरन् भक्त्वाभिप्रष्ठम् भविष्यात् भगवयेणम् पशवभुञ्जन्तमुपतिष्ठन्ते यजमानोपायेकपालः यदेकपालस्यावज्येत् यजमानस्यावज्येत् उद्वामाद्ये यजमानः प्रवामीयेत सदृशो लव्यः चतुर्षदिकवर्गो लोकः भूत्वाधिकभोगे यजमानमेव सुवर्गम् लोकम् गमयित्वा शेषसा समर्थयते यजमानो वा एककपालः सुवर्गो लोकाः मनीयः शेषकपालमाह मनीये ज्योति यजमानमेव सुवर्गम् लोकम् गमयते यद्भक्तेन निभिधान् भोगाल्लोकाध्यजमानमयुध्येत् सुधाजभोगे स्वर्गस्य लोकस्य समस्यै क्षत्रान्तव्येत देवलोकमभिजयेत् यद्दक्षिणापितलोकम् चक्षाकम् जयज्ञकम् भञ्जः चतुरङ्गे मनुष्यलोकमभिजयेत् प्रतिष्ठितो सद्यः जेकपालम्बेत्तम् धर्म्यालापभिवेगमनुपतिलक्षणः ध्यालापभिवेषः यतो न यज्ञः यज्ञम् यजमानः यजमानम् प्रजाः सत्मानप्रतिष्ठितोः तव्यः वाजिना विजये हव्यवाजस्योर्यः सेवैवाजिनः सानेव तद्यजते अथोऽखल्वाहो सन्दानम् दुवे वाजिनये तानेव तद्यजते यत्सानैवायन्द्रग्रहे सोमपानौ हयोपरिधय आदानम् वाजिनम् वाविधेयम् प्रवृत्यपरिधेयम्युभुजाय अन्तरादानाभ्याम् घातम् प्रयच्छेत् प्रवृत्यपरिधेयञ्जुहोगे विनाधानाभ्यामेन घातम् प्रयच्छति परिषन् वाजिनमानयते प्रजाले बलिः चेतो वाजिनम् प्रजाश्चेतो दधाति समभूमिः भक्षयन्ति एतत्स्वामपि सारेतो यजमानमुत्तमो भक्षयति पशवोदेवाजनम् यजमान एव पशोन् प्रतिष्ठापयन्ते प्रजापतिस्थविता भूत्वा प्रजाकृतला पालेन मत्स्यमन्यन्त आत्मासपारान् आवरुणो भूत्वा प्रजावरुणेनाध्यायत् सा प्रजावरुणविहीताः प्रजापतिम्पाधावम् नासमिच्छमानाः ेतान्द्रजापतिर्वर्णप्रजातान पश्यते कान्यलापये हैरवैः प्रजापर्णाधारमुञ्चते यद्वर्णप्रधातानुच्यन्ते प्रजानामवर्णग्राहाय आतान्दक्षिणापावण्यक्षणाधीरप्रसुतः हरेषाम् विजेषाम् दक्षिणपव्यधिमुदहन् ततो वैः प्रजानाम् दक्षिणम् बाहुम् प्रासारयत् षड्भीयाम् दक्षिणपोदयतिमुद्धन्ते प्रजानामेव तद्यजमानो दक्षिणम् बाहुम् प्रसारयति तत्रामुच्चन्दौभयाबाहुः यज्ञाभिजतज्ञश्च प्रथमात्राद्यम् जन्मे भवतः तत्रामात्रम् जंसौ उत्तरस्यान्वेद्यामुत्तरव्यतिमुपवति पशुपोपादुत्तरव्यतिः पशोनेवादन्ते यज्ञपरिधानम् परिच्छे एतद्ब्राह्मणान्येन पञ्चहरेयुञ्जे हरेकवेन्द्राज्ञे प्राणापानौ वा एतौ चरपाणाम् हरीन्द्राज्ञे हरेन्द्राज्ञापरे प्राणापानादेवावन्धे भोजपनम् वा एतौ चरपाणाम् हरीन्द्राज्ञे हरेन्द्राज्ञापरे ौषपणदेवावन्धे मारुत्यामिक्षा भवति कारुण्यामिक्षाः नेशेषनेनश्च भवतः पुनरा एव प्रजावरणपादान् मुञ्चति सोमसोभवने दत्त्वा च
समीपन्नाभ्यामपेक्षते प्रजापतिमन्नाभ्यन्नोपानमते सकलतेन सन्नानि भवन्ति अन्नाद्यस्यावरुध्यै सौम्यागले करीरामे सौम्यासदवाहुर्दिवावृत्तिञ्चावयते षट्करीराणि भवन्ति सौम्यैवाहुत्या दिवावृत्त्यमारुन्धे कालेकपाला भवति प्रधानानाम् कन्त्वाया प्रतिपूर्णङ्करम् भवार्चानि भवन्ति जातादेव प्रजावरणपाशान्मुञ्चते एकमतिरिक्तम् चमाणादेव प्रजावरणपाशान्मुञ्चते उत्तरस्यान्यायि हवेकुञ्चिधारयते दक्षिणायान्मारुते अपसुरमेवेनायनर्थे अथोपोषयमहते कर्त्वाद्ब्रह्मणश्च क्षत्वाश्चविषवर्णिपावक्षणैः मानुत्यापूर्वया प्रचलते हन्तमेवारयते वारुण्यवत्सरया हन्तमेव वर्णमर्पयते हृदयवाध्वर्यः करोति तत्त्वचित्तस्थाता करोति कर्त्वाचिर्थयाम् करोति सत्त्वावीराम् करोति कर्त्रीम् वाचयति मेऽभ्यामेवैनाम् करोति अथवतथैवैनामुपनयति शिर्जातकुन्धम् सन्नत्र ब्रूयात् ज्ञानम् ज्ञायुन्धात् असौ मे चारैर्निर्दिशेर् शिर्जिश्चैवैनम् वर्णपाशेण ग्राहयति तथाश्चानैहवामहीहर्त्ने पुरानयति अक्वतैवैनाम् शर्पत्ने पुरोणपाश्चामनब्रूयात् यथोजितमेव वर्णमेवत्योपाहमनीयः भ्रातृदेवत्यो दक्षिणः यदामनीयात् यजमानम् वर्णमाचेन्द्राहे कक्षिणेऽज्ञोच भवते धातव्यमेव वर्णपादेन ग्राहयति सूर्येण च भवति अन्यमेव वर्णमगते शीर्षन्नदीर्घानि च भवति शीर्षदेव वर्णमगते सत्यङ्गष्ठम् च भवति सत्यङ्गेव वर्णपादान्यमुच्यते हर्षन् कर्म कर्मकर्मविद्याः सेवानुसन्निरवदाय हयाभिधानभक्तेते पुनरवेतनाः वर्णविशेषम् वा एतद्यज्ञस्य यद्यजनाभिहेतस्यातिरिच्यते सुधास्तुनिःश्वातश्च विषयेश्चनिष्कासेन चामभिधमवेति वर्णविशेषेणैव वर्णमवेतने अपोपभिधमवेति हत्सुवे वरुणः साक्षादेव वर्णमवेतने प्रदेशो वर्णस्य माभिरित्याः वर्णवाचादेवयम् वर्ष्यते अप्रवेक्षमायन्ते अरुणस्याहन्तर्हित्येभोमहेत्याः समिदेवाद्यन्नमस्यन्त उपायन्ति हेतोमेवमैधेहेत्याः हेतुदेवात्मन्धत्ते देवासुराः संयत्तासन् होमिरब्रवीर मुनेगमयीनवचेतमोः काम् प्रेणेता अथासुरामुपविश्यसेति ेवाग्नेवदेवरोढमक्षातपालन्यगमन् स्वेन भागभेदेन प्रेतः सबुद्धानेकान्यगणयता सतो देवाभवन् परासुराः हिरग्नेवदेवरोढमक्षातपालन्यगमने अग्निमेवानेकवन्तश्चेन भागभेदेन प्रीणाति ीकानि जनयते साकम्भोज्येनाभ्यनायुक्तमतिकानि जनयते हेतुरात्मनायुधायन्तः यावाभिपायन् हे देवाभ्यस्तान्तमनेभ्यश्चरन्यगमन् ताञ्जावाभिभ्यामेवाभयतः समरन् यन्मभ्यस्तान्तमनेभ्यश्चरन्यगमते स
ध्यातृजान सन्तपते मध्यन्दिने निर्भवते सरिहेर्मे सन्तपते सदुद्भवते सर्वद एवेनान् सन्तपते हे देवाश्वविधिनः सन्तः सर्वाधान् दुग्धेन चरन्यवन् आशिताेवाद्योपवसाम कस्य वा एनम् कस्य वाश्वभवितेति हसतोपवने सस्याहुदत्कदास्तन् हिदेवाहुदस्यास्नन्ति से ब्रुवन् तस्माद्भवोऽस्यामिति मरुद्रोगमे निर्धरित्यर्भवन् संमरुद्रोगमे निर्ध्रोदिभवो ततोदयमाभवन् परासुराः यस्यैवम् विदतो मरुद्रोगमे निर्ध्रोभेदत्वमे भवत्यात्मनाः पराः प्रभ्रातुर्योभवति छन्दैर्यस्य पाकत्रा क्रियते असव्यम् तत् पाकत्रा वा एतत्क्रियते सन्नेध्वा पर्यद्भवति तथा विधेयन्वाः अत्रयाजा युज्यन्ते नानो याजाः श्रीराम् वेत प्राणाम् भवति आर्चभागो विदति हिर्यस्यैव चक्षुषेणान्तरेति मरुतो गृहमेऽधिलायति भागजेनैवेतान् समर्थयति अज्ञज्ञस्य कृतङ्गिनिर्पतिष्ठित्यै इदानीन्द्र भवति अशभो वा इदाः परिष्कारप्रजतिष्ठति हरिपत्ने गृहमेऽधीयस्याद् गृहमेऽध्येपत्याद् चित्तस्य यज्ञनिध्येत हिर्नास्त्रीयाद् अगृहमेऽधीयस्याद् मास्त्रयज्ञावृद्धेन प्रतिवेदम् पचेदुः कस्याराज्ञीयाद् गृहमेऽध्येन भवति साक्षयज्ञावृद्धेन ते देवाग्रमेऽधीयेनेत्वा आभिराभवन् आञ्चदाभ्यञ्जदा हनुवत्साणवादयन् हेभ्योऽसुराः सुसम्प्राहिन्वन् स्वादेनेषु लोकमहित्वा असुरान्तरक्षते गृहमेऽधीयेनेत्वा आजिता भवन्ति आञ्चते अभ्यञ्जते हनुवत्साणवादयन्ति भ्रातृव्यादेव तद्यजमानः कृतम् प्रहिणोति हे देवानुगमेऽधीयेनेष्ट्वा इन्द्रायणः अन्त्वानेवस्वैन्द्रो निहितभागमुपावर्तते कानिन्द्रो निहितभागमुपावर्तता गमेऽधीयेनेष्ट्वा इन्द्रायणः कारम् निगदभ्यात् इन्द्रदेवेन निहितभागमुपावर्तते दारुकपच्चेतुभोति कथम् समर्थयति ऋषभमाह्वयति सशक्तारेणः कथो इन्द्रगदे विषयजगमाभ्यादिव्यस्य इन्द्रवृत्तकम् हत्वा हराणम् परावतमगच्छत् अपाराधविमन्यमानः सोऽग्रवीर् कैतम् व्यादिश्यति हेरम् भरतो हरम् प्रणामहे कथवजम् व्यजराम अस्मभ्यमे रक्तसमगम् हरण्यनुख्यादायिके स्वजेन मध्यक्रेडन् सत्प्रेषिणाम् क्रेडत्वम् चन्द्रभ्यक्रेडद्धप्तसमगम् हरण्यनुत्यते विचित्ये स्वागतम् सौर्येणाभ्यराजन्धवते हेतच्चन्द्रे लोक इन्द्रो वृत्तमहन् समर्थ्ये हेतद्ब्राह्मणादेव पञ्चवदेंसे हेतुराह्मणैम् प्रार्थः अदेशमयेन्द्रस्तुरद्भवति उद्भागम् वा एतमिन्द्रमुदहरत सत्यम् हत्वा अन्यासदेवधारि यदेशायेन्द्रस्तरुद्भवति उद्भागमेवमानमुद्धरमे अन्यासप्रजापथि हैश्वकर्मण एकवादोभवति विश्वानाम् देवतेन कर्माणि कृतमानोवृन्धे हैश्वदेवेन प्रजापजः प्रजा असजद आवरुणप्रघादेर्वरुणपाशादमुञ्चते स्वागमेधेष्प्रत्यस्थापयत् शम्भये रुद्रन्निरवापयत यदिर्जेन सुवर्गम् लोकमगमयत् चन्द्रैश्वदेवेन यजते प्रजायव तद्यजमानस्तजते आवरुणप्रघादेर्वरुणपाशान्मुञ्चते स्वागमेधेष्प्रतिस्थापयते शम्भये रुद्रन्निरवदयत्
శ్రీకృత్యేన సుమంత్రం లోకం గమయతి దక్షిణత ప్రాచీనాభవతి దక్షిణాభ్యుగతనా ఉత్తరదేమోభిరేమే యస్కిందాదౌ పురుష ప్రవీయతేమస్వందోకే భవతి భోపాభిశుద్ధ్యోగ్యస్వాప్తమంతం అర్ధమాసారేతరోగ్యస్వాధమాసారేవ్రీణాది అధివాణ్యాయే బుద్ధే భవతి రాజే వచ్చం దర్పోన్నా సన్మనుష్యాణ ఉపలబ్ధో దేవానా అర్ధపితృణ అర్ధ ఉపమంథలి అర్ధోజిపితృణ హే గజోపమంథలి హే కాశిపితృణ దక్షిణోపమంథలి దక్షిణాబుద్ధిపితృణ అనారుభ్యోపమంథలి సర్ధిపితృణం గచ్చతి ఇమాం దిశం మే నిముద్ధంతి ఉపలేఖితేనస్చేర్జ్యంతే చతుస్రక్తిర్భవతి సర్వాణ్యర్థర ప్రసాదాభవతి సాతాహిదేవానాధీయతే అంతదోహిదేవానామాధీయతే దుర్జీయాద్భవతిజ్యావృత్యై పరిశ్రయతి అంతరిహితోహితలోకో మనుష్యలోకాత్వరుషిణం సద్దేవానా సన్మనుష్యానాం యత్సమూలం సర్పితృణాం సమూలం బృహద్భవతి వ్యావృత్యై దక్షిణాస్తి దక్షిణాభ్యుగణాం పరిజేతి శ్రీదేవాయితో లోకే విదన తానేవ క్రీణాది త్రిపున పరిజేతి షట్సంపద్యంతే షడ్వాతమ సౌనేవ క్రీణాది షట్సర్పణయజుదాగన్హీరా ప్రమాణికో యజమాన సన్నగన్హీరా అనాయతనస్యాహారోమేవ్యమాణిపతి ఆనాయతన క్షత్రియన్ పరిధేన్ పరిదుభ్యాజమానం పరిగణీరా కన్న పరిదభ్యాక్షాకం జయజ్ఞంభ్య సౌ పరిధే పరిదాది రక్షసాపరచి అసోవృత్యోరేవమానముత్సతి క్షత్రేణిత్రేణి భవిష్యుతాహరే హేత్రేవాగంసాగం ప్రమీరేన్ హేకైకమనోహీనాహరంజి హేకైకేషామన్వం చ ప్రమీయతే కశిపకశుపవ్యాయ ఉపవర్గనముపవర్గన్యాయ ఆంజనమాంజన్యాయ అభ్యంజనమభ్యంజన్యాయ యథాభాగమేనాంజేనాది అగ్నేభ్యమిద్యమానాయానుబ్రూహేత్యా ఏకామన్వాహేషాహిమిదనాహారావాసారయతిజ్ఞపరుషోణం జనమానస్థోర్వాదీకాయమరేణప్రజాయతే ఆజ్యాదేవతావసక్కారీణాది సంతతమవ్యతే సౌనాగం సంసత్యై శ్రీరైర్భక్పూర్మయాపనోనువాచ్యనయతి ద్వితీయా గమయతి రాజ్యయాకే వితర అన్నయేనాన్పూర్మయాపనోనువాచ్యనయతి రాత్రి ద్వితీయా
ऐनाजयति दक्षिणतमपदायुरन्धरिद्रामदिव्यावच्यै आप्रभयत्याश्रावयति हस्तप्रभयति प्रश्राश्रावयति स्वधानमयति वषत्करोति स्वधाकारोऽधिपितृणाम् स्वमुदीरयति स्वमत्रयाजाहिपितरः सोमम् चितवन्तयते संवत्सरोऽपि सोमक्षितवान् संवत्सरमेव तद्युजतिलो यजति एवैयद्वाः स पितरोपरिषदः तानेव तद्यजतिलेवायद्वानोऽभिषमेधिवः स पितरोऽस्वाः तानेव तद्यजति अग्निम् च व्यवहारम् यजति ేవతృష్టామంతి చిరసామే మనుష్యాణి ఉపతిష్టంతేవతిష్టంతేపతిష్టంతేంద్రాపజమిత్యాహ ప్రాణదేవ పురయుక్త హర్షన్ననీమదంతేతి కాళికపక్షమపతిష్టంతే హర్షన్ననీమదంతాసత్వోపతిష్టామహితి వా వేదాః అమీమదంతమితరస్వోన్యామిత్యభిప్రపద్యంతే అమీమదంతమితరోసత్వాభిప్రపద్యామహితి వా వేదాః అవపరిహించతి మహాజయ్యేవాజలే ప్రజారుద్రాంపతిష్యమానాదేవ ప్రజారుద్రాన్ నిరవదరత్ శేషకపాదా భవంతి ఏషదైవ రుద్రం నిరవదరత్ నాభిధారయతి అంతరమచారణకం రుద్రం కుర్యాత్ ఏకోన్ముఖేన యంతి తద్భిరుద్రస్య భాగభేదం ఇమాన్యయంతి రుద్రం నిరవదరత్ అంతరోపాపశుతానాభుక్తేనాతిష్ఠత అసౌతేరుద్ది స్యాత్ సమగ్రే పశుం నిర్దిశతి ేషవాగ్నీనాజ్జీషో నామ అగ్నివచ్చే మధుభోతి పద్మే మధ్యోతి ేషదేరుద్రభాగస్రాంబిగ్రామ్యాంగ్రామ్యాశ్రమేత్యాహిరమేత్యాహ వృత్యోర్ముఖ్యైమాదాయేతాంకేక్షన్
अप्रदे क्षमायन्ति अवपरिषिञ्चति रुद्रस्यान्तरित्यै तदा एषेष्मान्दाकाच्यन्ते ते ब्रह्मगेश्वरन्ति आदित्यम् तरम् पुनरेत्यनिर्वपति यम् वादिः अस्यामेव प्रतिष्ठन्ति।